श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् 51 सर्गः। इत्युक्त्वा हनुमान् तत्र चीरकृष्णाजिनाम्बरम् अब्रवीता महाभागां तापसीं धर्मचारिणीम् इदं प्रविष्टाः सहसा बिलं तिमिरसंवृतं क्षुत्पिपासा परिश्रान्ताः परिखिन्नाश्च सर्वशः महद्धरण्या विवरं प्रविष्टाः स्म पिपासिताः इमांस्तु एवं विधान् भावान् विविधान् अद्भुतोपमान् दृष्ट्वा वयं प्रव्यथिताः सम्भ्रान्ताः नष्टचेतसः कस्य एते काञ्चना वृक्षाः तरुणादित्यसन्निभाः शुचीनि अव्यवहाराणि मूलानि च फलानि च काञ्चनानि विमानानि राजतानि गृहाणि च टपनीयगवाक्षाणि मणिजाल आवृतानि च पुष्पिताः फलवन्तश्च पुण्याः सुरभिगन्धयः इवे जाम्बूनदमयाः पादपाः कस्य तेजसा काञ्चनानि च पद्मानि जातानि विमले जले कथं मत्स्याश्च सौवर्णाः दृश्यन्ते सह कच्छपैः आत्मनस्तु अनुभावात् वा कस्य वा एतत् तपोबलम् अजानतां नः सर्वेषां सर्वमाख्यातुमर्हसि एवमुक्ता हनुमता तापसी धर्मचारिणी प्रत्युवाच हनुमन्तं सर्वभूतहिते रथा मयो नाम महातेजा मायावी वानरश्रव तेन इदं निर्मितं सर्वं मायया काञ्चनं वनं पुरा दानवमुख्यानां विश्वकर्मा बभूवः येन इदं काञ्चनं दिव्यं निर्मितं भवनोत्तमम् स हि वर्षसहस्राणि तपस्तप्त्वा महद्वने पितामहाद्वरं लेभे सर्वम् औषधसं धनं विदाय सर्वं बलवान् कामेश्वरः तथा उवाच सुहितः कालं कश्चित् अस्मिन् महावने तम् अप्सरसि हेमायां सक्तं दानवपुङ्गवं विक्रम्य एव अशनिं गृह्य जगान ईशः पुरन्दरः इदं च ब्रह्मणा दत्तं हेमायै वनमुत्तमं शाश्वतः कामभोगश्च गृहं च इदं हिरण्मयं दुहिता मेरु सावर्णेः अहं तस्याः स्वयं प्रभा इदं रक्षामि भवनं हेमायाः वानरोत्तम मम प्रियसखी हेमा नृत्तगीत विशारदा तया दत्तवरा च अस्मि रक्षामि भवनं महत् किं कार्यं कस्य वा हेतोः कान्ताराणि प्रपद्यत कथं च इदं वनं दुर्गं युष्माभिः उपलक्षितं शुचीनि अव्यवहाराणि मूलानि च फलानि च भुक्त्वा पीत्वा च पानीयं सर्वं मे वक्तुमर्हसि इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 51 सर्गः सीतारामाभ्यां 52 सर्गः अथ तान् अब्रवीत् सर्वान् विश्रान्तान् हरियूतपान् इदं वचनमेकाग्रा तापसी धर्मचारिणी वानरा यदि वः खेदः प्रनष्टः फलभक्षणात् यदि च एतत् मया श्राव्यं श्रोतुमिच्छामि तां कथां तस्याः तद्वचनं श्रुत्वा हनुमान् मारुतात्मजः आर्जवेन यथा तत्त्वम् आख्यातुमुपचक्रमे राजा सर्वस्य लोकस्य वरुणोपमः रामो दाशरथिः श्रीमान् प्रविष्टः दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या सह भार्यया तस्य भार्या जनस्थानात् रावणेन कृता बलात् वीरः तस्य सखा राज्ञः सुग्रीवः नाम वानरः राजा वानरमुख्यानां येन प्रस्थापिता वयम् आचरिताम् आशां दक्षिणां यमरक्षितां सह एभिः वानरैः मुख्यैः अङ्गदप्रमुखैः वयं रावणं सहिताः सर्वे राक्षसं कामरूपिणं सीताया सह वैदेह्या मार्गद्वम् इति चोदिताः विचित्य तु वनं सर्वं समुद्रं दक्षिणां दिशं वयं बुभुक्षिताः सर्वे वृक्षमूलमुपाश्रिताः विवर्णवदनाः सर्वे ध्यानपरायणाः न अधिगच्छामहे पारं मग्नाः चिन्तां महार्णवे चारयन्तः ततश्चक्षुः दृष्टवन्तः महद्बिलं लतापादपसञ्चन्नं तिमिरेण समावृतम् अस्मात् हंसा जलखिन्नाः पच्चैः सलिलरेणुभिः कुरराः सारसाश्चैव निष्पतन्ति पतत्रिणः साधु अत्र प्रविशाम इति मया तु उक्ताः प्लवङ्गमाः तेषामपि सर्वेषां
अनुमानम् उपागतम् अस्मिन् निपतिताः सर्वे अपि अथ कार्यत्वरान्विताः ततो गाढं निपतिताः गृह्य हस्तैः परस्परम् इदं प्रविष्टाः सहसा बिलं तिमिरसंवृतम् एतन्नः कार्यम् एतेन कृत्येन वयमागताः तां च एव उपगताः सर्वे परिद्यूना बुभुक्षिताः आतिथ्यधर्मदत्तानि मूलानि च फलानि च अस्माभिः उपयुक्तानि बुभुक्षा परिपीडितैः यत्त्वया रक्षिताः सर्वे म्रियमाणाः बुभुक्षया ब्रूहि प्रत्युपकारार्थं किं ते कुर्वन्तु वानराः एवमुक्ता तु सर्वज्ञा वानरैः तैः स्वयं प्रभा प्रत्युवाच ततः सर्वान् इदं वानरयूथपान् सर्वेषां परितुष्टास्मि वानराणां तरस्विनां चरन्त्याः मम धर्मेण न कार्यम् इह केनचित् एवमुक्तः शुभं वाक्यं तापस्याः धर्मसंहितम् उवाच हनुमान् वाक्यं ताम् अनिन्दितलोचनां शरणं त्वां प्रपन्नाः स्मः सर्वे वै धर्मचारिणी यः कृतः समयः अस्मास्तु सुग्रीवेण महात्मना स तु कालः व्यतिक्रान्तः बिले च परिवर्ततां सा त्वम् अस्मात् बिलात् अस्मान् उत्थारयितुम् अर्हसि तस्मात् सुग्रीववचनात् अतिक्रान्तान् गतायुषः त्रातुमर्हसि नः सर्वान् सुग्रीवभयशङ्कितान् महच्च कार्यमस्माभिः कर्तव्यं धर्मचारिणी तच्चापि न कृतं कार्यमस्माभिः इह वासिभिः एवमुक्ता हनुमता तापसी वाक्यमब्रवीत् जीवता दुष्करं मन्ये प्रविष्टेन निवर्तितुं तपसः सुप्रभावेण नियम उपार्जितेन च सर्वानेव बिलात् तस्मात् तारयिष्यामि वानरान् निमीले यथा चक्षुंषि सर्वे वानरपुङ्गवाः न हि निष्क्रमितुं शक्यम् अनिमीलितलोचनैः ततो निमीलिताः सर्वे सुकुमार अङ्गुलैः करैः सहसा पिददुः दृष्टिं हृष्टाः गमनकाङ्क्षया वानराः तु महात्मानः हस्तरुद्ध मुखाः तदा निमेषान्तरमात्रेण बिलात् उत्थारताः तया उवाच सर्वान् तान् तत्र तापसी धर्मचारिणी निःसृतान् विषमान् तस्मात् समाश्वास्य इदम् अब्रवीत् एष विन्द्यो गिरिः श्रीमान् नानाद्रुमलतायुतः एष प्रस्रवणः शैलः सागरो अयं महा उदधिः स्वस्ति वो अस्तु गमिष्यामि भवनं वानरषभाः इत्युक्त्वा तद्बिलं श्रीमत्प्रविवेश स्वयं प्रभा इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 53 सर्गः सीतारामाभ्यां नमः 53 सर्गः ततस्ते ददृशुः घोरं सागरं वरुणालयम् अभिगर्जन्तं घोरैः ऊर्मिभिः आकुलं मयस्य मायाविहितं गिरिदुर्गं विचिन्वतां तेषामासकव्यतिक्रान्तः यो राज्ञा समयः कृतः विन्ध्यस्य तु गिरेः पादे सम्प्रपुष्पितपादपे उपविश्य महात्मानाः चिन्ताम् आपेदिरे तदा ततः पुष्प अधिभार अग्रान् लताशतसमावृतान् द्रुमान् वासन्तिकान् दृष्ट्वा बभूवुः भयशङ्किताः ते वसन्तमनुप्राप्तं प्रतिवेद्य परस्परं नष्टसन्देशकालार्ताः निपेतुः धरणीतले ततस्तान् कपिवृद्धांश्च शिष्टांश्चैव वनौकसः वाचा मधुरया आभाष्य यथावतो अनुमान्य च स तु सिंहवृषस्कन्धः पीन आयतभुजः कपिः युवराजः महाप्राज्ञः अङ्गदः वाक्यमब्रवीत् शासनात् कपिराजस्य वयं सर्वे विनिर्गताः मासपूर्णो बिलस्थानं हरयः किं नु बुध्यत वयम् आश्वयुजे मासी कालसंख्या व्यवस्थिताः प्रस्थिताः सोऽपि च अतीतः किम् अत कार्यम् उत्तरम् भवन्तः प्रत्ययं प्राप्ताः नीतिमार्गविशारदाः हितेषु अभिरताः भर्तुः निःसृष्टाः सर्वकर्मसु अप्रतिमाः सर्वे दिक्षु विश्रुतपौरुषाः मां पुरस्कृत्य निर्याताः पिङ्गाक्षपतिचोदिताः इदानीम् अकृतार्थानां मर्तव्यं न अत्र संशयः हरिराजस्य सन्देशम् अकृत्वा कः सुखी भवेत् अस्मिन् अतीते काले तु सुग्रीवेण कृते स्वयं प्रायोपवेशनं युक्तं सर्वेषां च मनौकसां तीक्ष्णः प्रकृत्या सुग्रीवः स्वामी भावे व्यवस्थितः न क्षमिष्यति नः सर्वान् अपराधकृतः गतान् अप्रवृत्तौ च सीतायाः पापमेव करिष्यति तस्मात् क्षमम् इह अद्य एव गन्तुं प्रायोपवेशनं त्यक्त्वा पुत्रांश दारांश्च धनानि च गृहाणि च ध्रुवं नः हिंसते राजा सर्वान्
प्रतिगतान् इतः वदेन अप्रतिरूपेण श्रेयान् मृत्युः इह एव नः न च अहं यव्वराज्येन सुग्रीवेण अभिषेचितः नरेन्द्रेण अभिषिक्तो अस्मि रामेण अक्लिष्टकर्मणा स पूर्वं बद्धवैरः मां राजा दृष्ट्वा व्यतिक्रमं घातयिष्यति दण्डेन तीक्ष्णेन कृतनिश्चयः किं मे सुहृद्भिः व्यसनं पश्यद्भिः जीवितान्तरे इह एव प्रायामाशिष्ये पुण्ये सागर रोदसी एतश्रुत्वा कुमारेण युवराजेन भाषितं सर्वे ते वानरश्रेष्ठाः करुणं वाक्यमब्रुवन् तीक्ष्णः प्रकृत्या सुग्रीवः प्रिय आरक्तश्च राघवः समीक्ष्य अकृतकार्यान्स्तु तस्मिंश्च समये गते अदृष्टायां च वैदेह्यां दृष्ट्वा चैव समागतान् राघवप्रियकामाय घातयिष्यति असंशयं न क्षमं च अपराधानां गमनं स्वामि पार्श्वतः प्रधानभूताश्च वयं सुग्रीवस्य समागताः इह एव सीतामन्वीक्ष्य प्रवृत्तिम् उपलभ्य वा नो चेत् गच्छामः तं वीरं गमिष्यामः यमक्षयं प्लवङ्गमानां तु भयार्दितानां श्रुत्वा वचः तारः इदं बभाषे अलं विषादेन बिलं प्रविश्य वसाम सर्वे यदि रोचते वः इदं हि मायाविहितं सुदुर्गमं प्रभूतपुष्पोदकभोज्यपेयम् इह अस्ति नः नैव भयं पुरन्दरात् न राघवात् वानरराजतो अपि वा श्रुत्वा अङ्गदस्य अपि वचः अनुकूलम् ऊचुश्च सर्वे हरयः प्रतीताः यथा न हन्येम तथा विधानम् असक्तम् अद्य एव विधीयतां नः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 53 सर्गः। सीतारामाभ्यां नमः। 54 सर्गः। तथा ब्रुवति तारेतो ताराधिपति वर्चसि अथ मेने हि हृतं राज्यं हनुमानङ्गदेन तत् बुद्ध्या हृष्टाङ्गया युक्तं चतुर्बलसमन्वितं 14 गुणं मेने हनुमान् वालिनः सुतम् आपूर्यमाणं शश्वच्च तेजोबलपराक्रमैः शशिनं शुक्लपक्षादौ वर्धमानम् इव श्रिया बृहस्पतिसमं बुद्ध्या विक्रमे सदृशं पितुः शुश्रूषमाणं तारस्य शुक्रस्य इव पुरन्दरं भर्तुः अर्थे परिश्रान्तं सर्वशास्त्रविशारदः अभिसन्धातुमारेभे हनुमानङ्गदं ततः स चतुर्णाम् उपायानां तृतीयम् उपवर्णयन् भेदयामास तान् सर्वान् वानरान् वाक्यसम्पदा तेषु सर्वेषु भिन्नेषु ततो अभीषयत् अङ्गदं भीषणैः विविधैः वाक्यैः कोप उपायसमन्वितैः त्वं समर्थतरः पित्रा युद्धे तारेय वैध्रुवं दृढं धारयितुं शक्तः कपिराज्यं यथा पिता नित्यम् अस्थिरचित्ता हि कपयः हरिपुङ्गव न अज्ञाप्यं विषहिष्यन्ति पुत्रधारं विना त्वया त्वां न एते हि अनुरञ्जेयुः प्रत्यक्षं प्रवदामि ते यथा अयं जाम्बवान् नीलः सुहोत्रश्च महाकपिः न हि अहं ते इमे सर्वे सामदानादिभिर्गुणैः दण्डेन न त्वया शक्याः सुग्रीवात् अपकर्षितुं विगृह्य आसनमपि आहुः दुर्बलेन बलीयसा आत्मरक्षाकरः तस्मात् विगृह्णीत दुर्बलः यां च इमां मन्यसे दात्रीं एतद् बिलम् इति श्रुतम् एतद् लक्ष्मणबाणानाम् ईषत् कार्यं विदारणं स्वल्पं हि कृतम् इन्द्रेण क्षिपदा हि अशनिं पुरा लक्ष्मणः निशितैः बाणैः बिन्द्यात् पत्रपुटं यथा लक्ष्मणस्य च नाराचाः बहवः सन्ति तद्विदाः वज्र अशनि संस्पर्शाः गिरीणाम् अपि धारकाः अवस्थानं यदैव त्वम् आशिष्यसि परन्तप तदैव हरयः सर्वे त्यजन्ति कृतनिश्चयाः स्मरन्तः पुत्रधाराणां नित्य उद्विग्नाः बुभुक्षिताः खेदिता दुःखशय्याभिः त्वां करिष्यन्ति पृष्ठतः सत्वं हीनः सुहृद्भिश्च हितकामैश्च बन्धुभिः तृणादभिभृश्य उद्विग्नः स्पन्दमानात् भविष्यसि न च जातो न हिंस्युः त्वां घोरा लक्ष्मणसायकाः अपवृत्तं जिगांसन्तः महावेगाः दुरासदाः अस्माभिस्तु गतं सार्धं विनीतवतुपस्थितम् आनुपूर्व्या तु सुग्रीवः राज्ये त्वां स्थापयिष्यति धर्मराजः पितृव्यः ते
प्रीतिकामः दृढव्रतः शुचिः सत्यप्रतिज्ञश्च सत्त्वां जातु न नाशयेत् प्रियकामश्च ते मातुः तदर्थं च अस्य जीवितं तस्य अपत्यं च नास्ति अन्यत् तस्मात् अङ्गदगम्यताम् इति श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे 54 सर्गः। सीतारामाभ्यां नमः। पंचपञ्चाशत् सर्गः। श्रुत्वा हनुमतो वाक्यं प्रश्रितं धर्मसंहितं स्वामी सत्कारसंयुक्तम् अङ्गदः वाक्यमब्रवीत् स्थैर्यम् आत्ममनःशौचं आनृशंस्यं यथा अथ आर्जवं विक्रमश्चैव धैर्यं च सुग्रीवे न उपपद्यते भ्रातुः ज्येष्ठस्य यो भार्यां जीवतः महिषीं प्रियां धर्मेण मातरं यः तु स्वीकरोति जुगुप्सितः कथं सधर्मं जानीते येन भ्रात्रा दुरात्मना युद्धाय अभिनियुक्तेन बिलस्य पिहितं मुखं सत्यात् पाणिगृहीतश्च कृतकर्मा महायशाः विस्मृतः राघवः येन स कस्य सुकृतं स्मरेत् लक्ष्मणस्य भयेन इह न अधर्मभयभीरुणा आदिष्टा मार्गितुं सीता धर्मः तस्मिन् कथं भवेत् तस्मिन् पापे कृतघ्ने तु स्मृतिभिन्ने छलात्मनि आर्यः को विश्वसेत् जातु तत्कुलीनः विशेषतः राजे पुत्रः प्रतिष्ठाप्य स गुणः निर्गुणो अपि वा कथं शत्रुकुलीनं मां सुग्रीवः जीवयिष्यति भिन्नमन्त्र अपराधश्च भिन्नशक्तिः कथं हि अहं किष्किन्धां प्राप्य जीवेयम् अनाथ इव दुर्बलः उपांशुदण्डेन हि मां बन्धनेन उपपादयेत् षटः क्रूरः नृशंसश्च सुग्रीवः राज्यकारणात् बन्धनाच्च अवसादात् मे श्रेयः प्रायोपवेशनम् अनुजानन्तो मां सर्वे गृहं गच्छन्तो वानराः अहं वः प्रतिजानामि न गमिष्यामि अहं पुरी इह एव प्रायमाशिष्ये श्रेयः मरणमेव मे अभिवादनपूर्वं तु राजा कुशलमेव च अभिवादनपूर्वं तु राघवौ बलशालिनौ वाच्यः तातः यवीयान् मे सुग्रीवः वानरेश्वरः आरोग्यपूर्वं कुशलं वाच्या माता रुमा च मे मातरं चैव मे ताराम् आश्वासयितुम् अर्हत प्रकृत्या प्रियपुत्रा स अनुक्रोशा तपस्विनी विनष्टम् इह मां श्रुत्वा व्यक्तं हास्यति जीवितम् एतावदुक्त्वा वचनं वृद्धान् तान् अभिवाद्य च विवेश च अङ्गदः भूमौ रुदन् दर्भेषु दुर्मनाः तस्य संविशतः तत्र रुदन्तः वानरषभाः नयनेभ्यः प्रमुमुचुः उष्णां वै वारि दुःखिताः सुग्रीवं चैव निन्दन्तः प्रशंसन्तश्च वालिनं परिवार्य अङ्गदं सर्वे व्यवसन् प्रायमासितुं तद्वाक्यं वालिपुत्रस्य विज्ञाय प्लवगर्षभाः उपस्पृश्य उदकं सर्वे प्राङ्मुखाः उपाविशन् दक्षिण अग्रेषु दर्भेषु तीरं समाश्रिताः मुमूर्षवः हरिश्रेष्ठाः एतच्छमं इति स्मः रामस्य वनवासं च क्षयं दशरथस्य च जनस्थानवधं चैव जटायुषः हरणं चैव वैदेह्याः वालिनश्च वधं तदा रामकोपं च वदतां हरीणां भयमागतं संविशद्भिः बहुभिः महीधरः महाद्रिकूटप्रतिमैः प्लवङ्गवैः बभूव सन्नादितनिर्धरान्तरः भृशं नदद्भिः जलदैः इव अम्बरम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 55 सर्गः। सीतारामाभ्यां नमः। 56 सर्गः। उपविष्टाः तु ते सर्वे यस्मिन् प्रायं गिरिस्थले हरयः गृध्रराजश्च तं देशम् उपचक्रमे सम्पातिर्नाम नाम्ना तु चिरजीवी विहङ्गमः भ्राता जटायुषः श्रीमान् विख्यातबलपौरुषः कन्दरात् अभिनिष्कर्म्य स विन्ध्यस्य महागिरेः उपविष्टान् हरीन् दृष्ट्वा हृष्टात्मा गिरमब्रवीत् विधिः किल नरं लोके विधानेन अनुवर्तते यथा अयं विहितः भक्ष्यः चिरात् मह्यम् उपागतः परम्पराणां भक्षिष्ये वानराणामृतम् उवाच एतद्वच पक्षी तान् निरीक्ष्य प्लवङ्गमान् तस्य तद्वचनं श्रुत्वा भक्ष्यलुब्धस्य पक्षिणः अङ्गदः परम
आयस्तः हनुमन्तमदाब्रवीत् पश्य सीतापदेशेन साक्षात् वैवस्वतः यमः इमं देशमनुप्राप्तः वानराणां विपत्तये रामस्य न कृतं कार्यं न कृतं राजशासनं हरीणाम् इयम् अज्ञाता विपत्तिः सहसा आगता वैदेह्याः प्रियकामेन कृतं कर्म जटायुषा गृध्रराजेन यत्तत्र श्रुतं वः तद् अशेषतः तथा सर्वाणि भूतानि तिर्यज्ञोनि गतानि अपि प्रियं कुर्वन्ति रामस्य त्यक्त्वा प्राणान् यथा वयम् अन्योन्यम् उपकुर्वन्ति स्नेहकारणयन्त्रिताः ततस्तस्य उपकारार्थं त्यजत आत्मानम् आत्मना प्रियं कृतं हि रामस्य धर्मज्ञेन जटायुषा राघवार्थे परिश्रान्ता वयं सम्यक्तजीविताः कान्ताराणि प्रपन्नाः स्म न च पश्याम मैथिलीं स सुखी गृध्रराजस्तु रावणेन हतोरणे मुक्तश्च सुग्रीवभयात् गतश्च परमां गतिं जटायुषः विनाशेन राज्ञः दशरथस्य च हरणेन च वैदेह्याः संशयं हरयः गताः रामलक्ष्मणयोः वासम् अरण्ये सखसीतया राघवस्य च बाणेन वालिनश्च तथाविध वधः रामकोपात् अशेषाणां राक्षसां च तथा वधं कैकेय्या वरदानेन इदं च विकृतं कृतं तद् असुकम् अनुकीर्तितं वचः भुवि पतितांश निरीच्य वानरान् वृषश्चकितं मतिः महामतिः कृपणम् उदाहृतवान् स गृध्रराजः तत्तु श्रुत्वा तदा वाक्यम् अङ्गदस्य मुखोद्गतम् अब्रवीत् वचनं गृध्रः तीक्ष्णतुण्डः महास्वनः को अयं गिरा घोषयति प्राणैः प्रियतरस्य मे जटायुषः वदं भ्रातुः कम्पयन्निव मे मनः कथमासीत् जनस्थाने युद्धं राक्षस गृध्रयोः नामधेयम् इदं भ्रातुः चिरस्य अद्य मया श्रुतम् इच्छेयं गिरिदुर्गाच्छ भवद्भिः अवतारितुं यवीयसः गुणज्ञस्य श्लाघनीयस्य विक्रमैः अधिदीर्घस्य कालस्य परितुष्टो अस्मि कीर्तना तदिच्छेयम् अहं श्रोतुं विनाशं वानरषभाः भ्रातुः जटायुषः तस्य जनस्थाननिवासिनः तस्य एव च मम भ्रातुः सखा दशरथः कथं यस्य रामः प्रियः पुत्रः ज्येष्ठः गुरुजनप्रियः सूर्य अंशुदग्धपच्च न शक्नोमि विसर्पितुम् इच्छेयं पर्वतात् अस्मात् अवतर्तुम् अरिन्दमाः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 55 सर्गः सीतारामाभ्यां नमः 57 सर्गः शोकाद्भ्रष्टस्वरमपि श्रुत्वा वानरयूथपाः श्रद्धदुः नैव तद्वाक्यं कर्मणा तस्य शङ्किताः ते प्रायमुपविष्टाः तु दृष्ट्वा गृध्रं प्लवङ्गमाः चक्रुः बुद्धिं तदा रौद्रां सर्वान् नः भक्षयिष्यति सर्वथा प्रायमासीनान् यदि नः भक्षयिष्यति कृतकृत्याः भविष्यामः क्षिप्रं सिद्धम् इदो गताः एतां बुद्धिं ततश्चक्रुः सर्वे ते हरियूथपाः अवतार्य गिरेः शृङ्गात् गृध्रम् आह अङ्गदः तदा बभूव रजसः नाम वानरेन्द्रः प्रतापवान् मम आर्यः प्रार्थिवः पच्छिन् धार्मिकौ तस्य च आत्मजौ सुग्रीवश्चैव वाली च पुत्रौ गणबलौ उभौ लोके विश्रुतकर्म अभूत् राजा वाली पिता मम राजा कृष्णस्य जगतः इक्ष्वाकूणां महारथः रामो दाशरथिः श्रीमान् प्रविष्टः दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या सह भार्यया पितुर्निदेशनिरतः धर्मं पन्थानम् आश्रितः तस्य भार्या जनस्थानात् रावणेन हृता बलात् रामस्य तु पितुः मित्रं जटायुः नाम गृध्रराट् ददर्श सीतां वैदेहीं क्रियमाणां विहाय सा रावणं विरतं कृत्वा स्थापयित्वा च मैथिलीं परिश्रान्तश्च वृद्धश्च रावणेन हतोरणे एवं गृध्रः हतः तेन रावणेन बलीयसा संस्कृतश्चापि रामेण जगामगतिमुत्तमां ततो मम पितृव्येन सुग्रीवेण महात्मना चकार राघवः सख्यं सो अवदीत् पितरं मम पित्रा निरुद्धः हि सुग्रीवः सचिवैः सह निहत्य वालिनं रामः
तम् अभिषेचयत् स राज्ये स्थापितः तेन सुग्रीवः वानरेश्वरः राजा वानरमुख्यानां तेन प्रस्थापिता वयम् एवं रामप्रयुक्तास्तु मार्गमाणाः ततस्ततः वैदेहीं न अधिगच्छामः रात्रौ सूर्यप्रभामिव ते वयं दण्डकारण्यं विचिन्त्य सुसमाहिताः अज्ञानातो प्रविष्टाः स्म धरण्या विवृतं बिलं मयस्य माया विहितं तद् बिलं च विचिन्वता व्यतीतः तत्र नः मासः यो राज्ञा समयकृतः ते वयं कविराजस्य सर्वे वचनकारिणः कृतां संस्थाम् अतिक्रान्ताः भयात् प्रायमुपासिताः क्रुद्धे तस्मिन् स्तु काकुस्ते सुग्रीवे च लक्ष्मणे गतानामपि सर्वेषां तत्र नः नास्ति जीवितम् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 57 सर्गः सीतारामाभ्यां नमः 58 सर्गः इत्युक्तः करुणं वाक्यं वानरैः त्यक्तजीवितैः स बाष्पः वानरान् गृध्रः प्रत्युवाच महास्वनः यवीयान् स मम भ्राता जटायुर्नाम वानराः यम् आख्यात हतं युद्धे रावणेन बलीयसा वृद्धभावात् अपक्षत्वात् शृण्वन् तदपि मर्शये न हि मे शक्तिः अस्ति अद्य भ्रातुः वैरविमोचने पुरा वृत्रवदे वृत्ते स च अहं च जयैषिणौ आदित्यम् उपयातौ स्वः ज्वलनं रश्मिमालिनम् आवृत्य आकाशमार्गेण जवेन स्वर्गतौ वृषं मध्यं प्राप्ते तु सूर्ये तु जटायुः अवसीदति तमहं भ्रातरं दृष्ट्वा सूर्यरश्मिभिः अर्दितं पक्षाभ्यां छादयामास स्नेहात् परमविह्वलं निर्दग्धपत्रः पतितः विन्द्ये अहं वानरर्षभाः अहम् अस्मिन् वसन् भ्रातुः प्रवृत्तिं न उपलक्षये जटायुषस्तु एवमुक्तः भ्रात्रा सम्पातिना तदा युवराजः महाप्राज्ञः प्रत्युवाच अंगद तदा जटायुषः यदि भ्राता श्रुतं ते गदितं मया आख्याहि यदि जानासि निलयं तस्य रक्षसः अदीर्घदर्शिनं तं वै रावणं राक्षसादमम् अन्तिके यदि वा दूरे यदि जानासि शंसनः ततो अब्रवीत् महातेजा भ्राता ज्येष्ठः जटायुषः आत्मा अनुरूपं वचनं वानरान् सम्प्रहर्षयन् निर्दग्धपक्षः गृध्रो अहं गतवीर्यः प्लवङ्गमाः वाङ्मात्रेण तु रामस्य करिष्ये साहाय्यमुत्तमं जानामि वारुणान् लोकान् विष्णोः त्रैविक्रमानपि देवासुरविमर्दांश्च हि अमृतस्य विमन्तनं रामस्य यद् इदं कार्यं कर्तव्यं प्रथमं मया जरया च कृतं तेजः प्राणाश्च शिथिला मम तरुणी रूपसम्पन्ना सर्वाभरणभूषिता क्रियमाणा मया दृष्टा रावणेन दुरात्मना क्रोशन्ति राम रामेति लक्ष्मणेति च भामिनी भूषणानि अपविद्यन्ति गात्राणि च विदुन्वति सूर्यप्रभा इव शैलाग्रे तस्याः कौशेयमुत्तमम् असिते राक्षसे भाति यथा वा तडिद् अम्बुदे तां तु सीतामहं मन्ये रामस्य परिकीर्तनाशु यथां मे कथयतः निलयं तस्य रक्षसः पुत्रः विश्रवसः साक्षात् भ्राता वैश्रवणस्य च अद्यास्ते नगरीं लङ्कां रावणो नाम राक्षसः इतो द्वीपे समुद्रस्य सम्पूर्णे शतयोजने तस्मिन् लङ्कापुरी रम्या निर्मिता विश्वकर्मणा जाम्बूनमयैः द्वारैः चित्रैः काञ्चनवेदिकैः प्रासादैः हेमवर्णैश्च महद्भिः समाकृता प्राकारेण अर्कवर्णेन महता च समन्विता तस्यां वसति वैदेही दीना कौशेयवासिनी रावण अन्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता जनकस्य आत्मजां राज्ञः तस्यां द्रक्ष्यत मैथिलीं लङ्कायामथ गुप्तायां सागरेण समन्ततः सम्प्राप्य सागरस्य अन्तं सम्पूर्णं शतयोजनम् आसाद्य दक्षिणं तीरं ततो द्रक्ष्यत रावणं तत्रैव त्वरिताः क्षिप्रं विक्रमद्वं प्लवङ्गमाः ज्ञानेन खलु पश्यामि दृष्ट्वा प्रति आगमिष्यथ आद्यः पन्था कुलिङ्गानां ये च अन्ये धान्यजीविनः द्वितीयः बलिभोजानां ये च वृक्षफल अशनाः वासाः तृतीयं गच्छन्ति क्रौञ्चाश्च कुररैः सह शेनाश्चतुर्थं गच्छन्ति गृध्रा गच्छन्ति पंचमं बलवीर्य उपपन्नानां रूपयवनशालिनां षष्ठः तु पन्था हंसानां वैनतेयगतिः परा वैनतेयाच्च नः जन्म सर्वेषां वानरर्षभाः
गर्हितं तु कृतं कर्म येन स्म पिशिताशिनः प्रतिकार्यं च मे तस्य वैरं भ्रातृकृतं भवेत् इहस्तः अहं प्रपश्यामि रावणं जानकीं तथा अस्माकमपि सौपर्णं दिव्यं चक्षुर्बलं तथा तस्मादाहारवीर्येण निसर्गेण च वानराः ओ आयोजनशतात् स अग्रात् वयं पश्यामः नित्यशः अस्माकं विहिता वृत्तिः निसर्गेण च दूरतः विहिता वृक्षमूले तु चरणयोदिनाम् उपायः दृश्यतां कश्चित् लङ्घने लवणाम्बसः अभिगम्य तु वैदेहीं समृद्धार्था गमिष्यत समुद्रं नेतुमिच्छामि भवद्भिः वरुणालयं प्रदास्यामि उदकं भ्रातुः स्वर्गतस्य महात्मनः ततो नीत्वा तु तं देशं तीरेण नदीपथेः निर्दग्धपक्षं सम्पातिं वानराः सुमहौजसः तं पुनः प्रापयित्वा च तं देशं पतगेश्वरं बभूवुः वानराः हृष्टाः प्रवृत्तिम् उपलभ्यते इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 58 सर्गः सीतारामाभ्यां नमः। 59तमः सर्गः ततस्तद् अमृत आस्वादं गृध्रराजेन भाषितं निशम्य वदता कृष्टाः ते वचः प्लवकर्षभाः जाम्बवान् वानरश्रेष्ठः सह सर्वैः प्लवङ्गमैः भूतलात् सहसा उत्थाय गृध्रराजानम् अब्रवीत् क्व सीता केन वा दृष्टा को वा हरति मैथिलीं तदा आख्यातु भवान् सर्वं गतिः भव वनौकसां को दाशरथि बाणानां वज्रवेगनिपातिनां स्वयं लक्ष्मणमुक्तानां न चिन्तयति विक्रमं स हरीन् प्रति सम्मुक्तान् सीताश्रुतिसमाहितान् पुनराश्वासयन् प्रीत इदं वचनमब्रवीत् श्रूयतामिह वैदेह्याः यदा मे हरणं श्रुतं येन चापि मम आख्यातं यत्र च आयतलोचना अहमस्मिन् गिरौ दुर्गे बहुयोजनमायते चिरात् निपतितः वृद्धः क्षीणप्राणपराक्रमः तं मां एवं गतं पुत्रः स पार्श्वः नामतः आहारेण यथा कालं बिभर्ति पतताम्बरः तीक्ष्णकामस्तु गन्धर्वाः तीक्ष्णकोपा भुजङ्गमाः मृगाणां तु भयं तीक्ष्णं ततस्तीक्ष्णक्षुधा वयं स कदाचित् क्षुधार्तस्य मम आहार अभिकाङ्क्षिणः गतसूर्याग्नि प्राप्तः मम पुत्रः कि अनामिषः स मया आहारसंरोधात् पीडितः प्रतिवर्धनः अनुमान्य यथा तत् इदं वचनमब्रवीत् अहं तात यदा कालम् आमिषार्थी खम् आप्लुतः महेन्द्रस्य गिरेः द्वारम् आवृत्य सुसमाश्रितः तत्र सत्त्वसहस्राणां सागरान्तचारिणां पन्तानम् एको अद्यवसं सन्हृदो निरोधिम् अवाङ्मुखः तत्र कश्चित् मया दृष्टः सूर्योदयसमप्रभां त्रितयम् आधाय गच्छन् वै भिन्न अञ्जनचयोपमः स्त्रियम् आदाय गच्छन् वै भिन्न अञ्जनचयोपमः सो अहम् अव्यवहारार्थं तौ दृष्ट्वा कृतनिश्चयः तेन साम्ना विनीतेन पन्तानम् अनुयाचितः न हि सोम उपपन्नानां प्रकर्ता विद्यते भुवि नीचेषु अपि जनः कश्चित् किमङ्गमद्विदः स यातः तेजसा व्योम संक्षिपन् इव वेगितः अत अहं केचरैः भूतैः अभिगम्य समाजितः दिष्ट्या जीवति सीता इति हि अब्रुवन् मां महर्षयः कथञ्चित् स कलत्रः असौ गतः ते स्वस्ति असंशयम् एवमुक्तः ततो अहं तैः सिद्धैः परमशोभनैः स च मे रावणः राजा रक्षसां प्रतिवेदितः पश्यन् दाशरथेः भार्यां रामस्य जनकात्मजां भ्रष्टा आभरणकौशेयां शोकवेगपराजितां रामलक्ष्मणयोः नाम क्रोशन्ति मुक्तमूर्धजाम् एष काल अत्ययः तात इति वाक्यविदाम्बरः एतदर्थं समग्रं मे सुपार्श्वः प्रत्यवेदयत् तच्छ्रुत्वा अपि हि मे बुद्धिः न आसीत् काचित् पराक्रमे उपेक्षो हि कथं पक्षी कर्म किञ्चित् समारभेत् यत्तु शक्यं मया कर्तुं वाग् बुद्धिगुणवर्थिना श्रूयतां तत्र वक्ष्यामि भवतां पौरुषाश्रयं वाङ्मतिभ्यां हि सर्वेषां करिष्यामि प्रियं हि वः यद्धि दाशरथेः मर्म तत् न अत्र संशय
यद्धि दाशरथेः कार्यं मम तत् न अत्र संशयः। तद्भवन्तः मतिश्रेष्ठाः बलवन्तः मनस्विनः प्रहिताः कपिराजेन देवैः अपि दुरासदाः रामलक्ष्मणबाणाश्च विहिताः कङ्कपत्रिणः त्रयाणामपि लोकानां पर्याप्ताः त्राणनिग्रहे। कामं खलु दशग्रीवः तेजोबलसमन्वितः भवतां तु समर्थानां न किञ्चित् अभिदुष्करं तद् अलं कालसङ्गेन क्रियतां बुद्धिनिश्चयः न हि कर्मसु सज्जन्ते बुद्धिमन्तः भवद्विदाः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 19षष्टितमः सर्गः। सीतारामाभ्यां नमः। षष्टितमः सर्गः। ततः कृतौदकं स्नातं तं गृध्रं हरियूतपाः उपविष्टाः गिरौ रम्ये परिवार्य समन्ततः तमङ्गदमुपासीनं तैः सर्वैः हरिभिः वृतं जनितप्रत्ययः हर्षा सम्पातिः पुनरब्रवे कृत्वा निश्शब्दमेकाग्राः शृण्वन्तु हरयो मम तथ्यं सङ्कीर्तयिष्यामि यदा जानामि मैथिलीम् अस्य विन्ध्यस्य शिखरे पतितो अस्मि पुरा अनग सूर्यतापपरीत अङ्गः निर्दग्धः सूर्यरश्मिभिः लब्धसज्ञः तु षड्रात्रात् विवशः विह्वलन् इव वीक्षमाणः दिशः सर्वाः न अभिजानामि किञ्चन ततस्तु सागरान् शैलान् नदीः सर्वाः सरांसि च वनानि च प्रदेशांश्च निरीक्ष्य मतिरागता हृष्टपक्षिगणाकीर्णः कन्दर उदरकूटवान् दक्षिणस्य उददेः तीरे विन्द्यः अयम् इति निश्चितः आसीत् च अत्र आश्रमं पुण्यं सुरैः अपि सुपूजितं ऋषिर्निशाकरः नाम यस्मिन् उग्रतपः अभवत् 8 वर्षसहस्राणि तेन अस्मिन् ऋषिणा गिरौ वसतः मम धर्मज्ञे स्वर्गते तु निशाकरे अवतीर्य च विन्द्याग्रात् कृष्णेन विषमात् शनैः तीक्ष्णदर्भां वसुमतीं दुःखेन पुनरागतः तं ऋषिं दृष्टकामो अस्मि दुःखेन अभ्यागतो भृशं जटायुषा मया चैव बहुशो अधिगतो हि सः तस्य आश्रमपदाभ्यासे बहुवाताः सुगन्धिनः वृक्षः न अपुष्पितः कश्चित् अपलः वा न दृश्यते उपेत्य च आश्रमं पुण्यं वृक्षमूल उपाश्रितः द्रष्टुकामः प्रतीक्षे च भगवन्तं निशाकरम् अतः पश्यामि दूरस्थं ऋषिं ज्वलिततेजसं कृत अभिषेकं दुर्दर्शम् उपावृत्तम् उदङ्मुखं तं वृक्षाः स्रुमराः व्याघ्राः सिंहा नानासरीसृपाः परिवार्य उपगच्छन्ति दातारं प्राणिनः यथा ततः प्राप्तं ऋषिं जिज्ञात्वा तानि सत्त्वानि वय्ययुः प्रविष्टे राजनि यथा सर्वं स अमात्यकं बलं ऋषिः तु दृष्ट्वा मां तुष्टः प्रविष्टश्च आश्रमं पुनः मुहूर्तमात्रात् निर्गम्य ततः कार्यम् अपृच्छत सौम्य वैकल्यता दृष्ट्वा रोम्णां ते न अवगम्यते अग्निदग्धौ इमौ पक्षौ प्राणश्चापि शरीरके गृध्रौ द्वौ दृष्टपूर्वौ मे मातरिश्वसमौ जवे गृध्राणां चैव राजानौ भ्रातरौ कामरूपिणौ ज्येष्ठः आवितः त्वं सम्प्राप्ते जटायुः अनुजः तव मानुषं रूपमास्ताय गृह्णीतां चरणौ मम किं ते व्याधिसमुत्थानां पक्षयः पतनं कथं दण्डो वा अयं दृढकेन सर्वमाख्याहि पृच्छतः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 6ष्टितमः सर्गः। सीतारामाभ्यां नमः।